मर्जये मास्मे क्षत्राणि धारयेन क्रीडन्दस्त्वा सुमनसस्तभेमाभिद्युम्नादस्थिवागुंसो जनानाम् यस्त्वा स्वश्वस्तु हिरण्यो अग्न उपयादि वसुमतारथेन तस्यत्राता भवसि तस्य सखायस्तादित्यमानुषग्युजोषत् महोरुजामि बन्धुता वचोभिस्तन्माभिदुर्गोतमादन्दियाय त्वन्नो अस्य वचसष्टिगिद्ध्यहोदर्यविष्ठ शुक्रदोदमूनाः अस्वप्रयस्तरणयः सुषेवा अतन्द्रासो भृगा अश्रमिष्ठाः ते पायवसध्रियञ्च निषद्याग्नेतवनः पान्त्वमूरा ये पायवो मामते यन्ते अग्ने पश्यन्तो अन्धन् दुर्क्षन्तरक्षतान् सुकृतो विश्ववेदा दिप्सन्धयित्रिभवो नाहदेभुः त्वया भयगोसधन्यस्तोदास्तव प्रणीत्यश्यामवाजान् उभाषगुंसासोदय सत्यदा ते नष्ठुया गृणः ह्यह्रयाण अयादे अग्ने समिधा विधेम प्रतिस्तोमगोशस्य मानं गृभाय दहाशसो रक्षसः पाह्यस्मान् द्रुहो निदो मित्रमहो अवद्यात् रक्षोहनं वाजिनमाजि घर्मि मित्रं प्रतिष्ठमुपयामि शर्म शिशानो अग्निः क्रतुभिः समिद्धः स नो दिवासरिषः पातु नक्तम् विद्योदिषा बृहता भात्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्माया सहते दुरे वा शिशीते शृङ्गे रक्षसे विनिक्षे उदस्वानासो दिविशन्तग्ने स्तिक्मायुधा रक्षसे हन्तवाहु मरेचिदस्य प्ररुजन्ति भामानवरन्ते परिबाधो अदेवी इन्द्रं वो विश्वदत्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रं नरो नेमधिताः वन्दे यत्पार्याय नजते धियस्ताः शूरो नृषादाशवसश्च कान आगोमति व्रजे भजा त्वन्नः इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रतानि त आवृणे अनुदेताय मह इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहो यजत्रेन्द्रदेवेभिरनुते नृषह्ये आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिर्हरीर्घश्रुत्तम इन्द्रस्य धर्मो अतिथिः आमासु पक्वमैरया सूर्य गोरोहयो दिवि घर्मन् न सामन्तपदासु वृत्तिभिर्जुष्टम् गिर्वनसे गिरः इन्द्रमित्राधिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रम् वाणीरनोषदा गायन्ति त्वा गायत्रिणोऽर्चञ्चर्कमर्किणः ब्रह्माणस्पाशदक्रदबुद्भकोशमिव ये मिरे अगुंहोमुजे प्रभरे मामनीषामोषिष्ठता पुन्ने सुमतिम् गृणाना
इदमिन्द्र प्रदेहव्यङ्गृभाय सत्या सन्धु यजमानस्य कामाः विवेशयन्माधिषणाधिजानस्तवै पुरा भार्यादिन्द्रमह्नः अगोहो यत्र पीपरत्यथा नो भावे भयान्तमुभये हवन्दे यो वैताम् ब्रह्मणो वेद अमृतेनामृताम् पुरीम् तस्मै ब्रह्मज ब्रह्मज आयुः कीर्तिम् प्रजाम् ददुः श्रियः कान्दाय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् वन्देऽहं जगद्वल्लभं दुर्लभं Oh,
चल तेरा सुतलु प्राकारा
गुण सांद्र महिमा हरिये आड़ी दनी
Thank you.